त्कवीकृतश्रीनृसिंह अष्टकस्तोत्रम् श्रीरमाकुचाग्रभासि रसं तापनाङ्ग्रिसारसं सदा दयासुधारसं कुन्दशुभ्रशारदारविन्दचन्द्रसुन्दरं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये पापपाशमोचनं विरोचनेन्दुलोचनं फाललोचनादिदेव सन्नुतं महोन्नतं शेषतल्पशायिनं मनोरथप्रदायिनं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये सञ्चरः सटाजटाभिरुन्नमेघमण्डलं भैरवारवाटः दीनलोकसादरं धराभरं जटाधरं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये शाकिनीपि शाचिघोरढाकिनी भयङ्करं ब्रह्मराक्षसव्यथाक्षयंकरं शिवङ्करम् देवतासुहृत्तमं दिवाकरं सुधाकरं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये मत्स्यकूर्वक्रोढनारसिंहवामनाकृतिं भार्गवं रघुद्वहं प्रलम्बु गर्पुरापहं बुद्धकल्किविग्रहं जगद्विरोधिनिग्रहं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये धारुणीवधूमणि गृहीतपादपल्लवं नन्दगोष्ट्रवल्लवी सती मायिनां विशारदं भवाम्बुराशिपारदं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये मोहतापहारिणं गदारथाङ्गदारिणं श्रीमनोविहारिणं विदेहजोर्निवारिणं दानवेन्द्रवैरिणं तपोधनेष्टकारिणं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये रामसत्कविप्रणीतमेतदष्टका शिवं महोग्रपातकान्तकम् महोग्रपातकान्तकं जल्पितां निरन्तरं समस्तकामपूरकं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये इति रामसत्कवीकृतश्रीनृसिंह अष्टकस्तोत्रम्